सांस्कृतिक मूल्यानाम् अग्रदूतः श्रीरामः। श्रीरामः सांस्कृतिक मूल्यानाम् अग्रदूतो वर्तते। रामः जीवनदर्शनस्य प्रेरणा पुरुषो वर्तते। रामः मर्यादा पुरुषोत्तमः कथ्यते। कारणमस्ति तेन मनुना धर्मस्य यत् स्वरूपं प्रतिपादितं तत्सर्वं रामेण आचरितम्। वेदव्यासः कथयति श्रीमद्भागवत महापुराणे त्यक्त्वा सुदुस्तजसुरेप्सितराज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यदगादरण्यं मायामृगं दैत्य एप्सितमन्वधावत् वन्दे महापुरुषते चरणारविन्दम्। मन्ये भगवान् श्रीरामः न केवल भारतीय संस्कृतेः अपितु विश्व संस्कृतेः संचेतना पुरुषो वर्तते। वयं सर्वे जानीमः संस्कृत साहित्ये लौकिकाख्यानमयी कविता वाल्मीकिना प्रारभ्यते। तस्य विश्वविश्रुता कृतिः वर्तते रामायणम्। रामायणम् आदिकाव्यम्। रामकथायाः प्रवर्तकम् महाकाव्यम् रामायणम् वर्तते। लोकाभिमुखी कवितायाः नायकः आदर्शचरितसम्बलितः भवेत्। जनानां कृते सर्वथा अनुकरणीयः भवेत्। वयं सर्वे जानीमः कवितायाः मुख्यप्रयोजनम् किमस्ति? मुख्यप्रयोजनम् अस्ति लोककल्याणम्। लोककल्याणमयं काव्यं रचयितुं वाल्मीकिः नारदस्य पार्श्वे गत्वा पृच्छति। किं पृच्छति? कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञस्य कृतज्ञश्च सत्यवाक्यो दृढव्रतः। नारद महर्षिणा वाल्मीकि हृदये स्थापितः नायकः प्रकाशीकृतः। तेन आदर्शचरित सम्मलितः नायकः श्रीरामः व्याख्यातः। न केवलं भारतीय साहित्ये अपितु विश्व साहित्ये रामः प्रेरणा पुरुष रूपे समादृतः। स्वयं वाल्मीकि रामायणे कथयति परं कवीनाम् आधारम् इदमेव रामायणस्य उपजीव्यत्वम्। मुरारिः संस्कृत साहित्यस्य महनीयः कविः वर्तते। तस्य रचना वर्तते अनर्घ राघवः। मन्ये अनर्घ राघवः महत्वपूर्णा रचना वर्तते संस्कृत साहित्यस्य। तस्मिन् महाकाव्ये मुरारी कथयति रामस्य चरितः कुत्रापि न लभ्यते। मन्ये रामस्य विलक्षणः चरितः कुत्रापि न लभ्यते। यदि क्षुण्णं पूर्वैरिति जहति रामस्य चरितं गुणैरेतावद्भिः जगति पुनरन्युजेति कः। भोजराजः संस्कृत साहित्यस्य प्रशस्तः कविः वर्तते। तस्य महत्वपूर्णा कृतिः वर्तते रामायण चम्पू इति। तस्मिन् काव्ये भोजराजः कथयति रामस्य चरितं प्रतिपादयन् रामस्य चरितं गंगाजलसदृशं पवित्रमयं वर्तते। सः कथयति वाल्मीकि गीति रघुपुंगव कीर्तिलेशैः तृप्तिं करोमि पधुना बुधानां। रामस्य आदर्श चरितं प्रतिपादयन् हिंदी भाषायाः प्रशस्तः कविः जयशंकर प्रसादः कथयति राम तुम्हारा व्रत आप ही काव्य है, कोई कवि बन जाए सहज संभाव्य है। मन्ये परवर्ती काव्य धारायाः प्रेरणा पुरुषः रामः वर्तते। रामकथा अमरा कथा वर्तते। रामकथायाः अमरता वाल्मीकिना प्रतिपादिता वाल्मीकि रामायणे। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायण कथा लोकेषु प्रचरिष्यति। वयं सर्वे जानीमः लोकानुकीर्तनं काव्यम्। कविः लोके यत्किमपि पश्यति तत्सर्वं काव्ये प्रतिपादयति। साहित्यस्य नायकः रामः भारतीय संस्कृतेः उन्नायकरूपे समादृतोऽस्ति। रामो विग्रहवान् धर्मः। रामः कथं विग्रहवान् धर्मः? मन्ये धर्मस्य यानि कानि घटकतत्त्वानि सन्ति तत्सर्वं रामेण आचरितम्। इदमेव कारणं रामो विग्रहवान् धर्मः। भगवतः रामस्य कृते लोकः अतिमहत्वपूर्णः वर्तते। वाल्मीकि रामायणे रामः स्वयं उद्घोषयति अप्यहं जीवितां जहियां त्वां वा सीते स लक्ष्मणां न तु प्रतिज्ञां संसृत्य ब्राह्मणेभ्यो विशेषतः। परवर्ती साहित्येऽपि रामस्य एषा प्रतिज्ञा द्रष्टुं शक्यते। मन्ये उत्तररामचरिते रामः स्वयं कथयति तत्र स्नेहं दयां च सौख्यं च यदि वा जानकीमपि। मन्ये लोकाराधनाय लोकस्य आराधनाय रामः सर्वं
त्यक्तुं शक्यते। इदमेव रामस्य लोकनायकत्वम्। मन्ये रामस्य एतादृशं विलक्षणं व्यक्तित्वं वर्तते। अद्य नायकानां कृते तत् व्यक्तित्वं निश्चितत्वेन प्रेरणास्पदं वर्तते। प्रोफेसर रहस्यविहारी द्विवेदी महाभागस्य 8 सर्गात्मकं महाकाव्यं वाल्मीकिरामीयं कथानकदृष्ट्या श्रीमद् वाल्मीकि रामायणमनुसृत्य प्रवर्तते। तथापि भारतराष्ट्रस्य वर्तमान समस्यानां समाधानसूत्रैरनुस्यूतत्वात् सरल संवादात्मकत्वात् नवाचार विचार मौलिकत्वाच्च साम्प्रतिक सहृदय हृदयान् विशेषेण आवर्जयति। मन्ये प्रोफेसर रहस्यविहारी द्विवेदी महाभागस्य एषा कृतिः रामायणस्य उत्तरचरितम् आधृत्य रचितं वर्तते। श्रीरामः रामायण प्रोक्त गुणेष्वयं कविवर्यस्तस्य भगवतो राष्ट्रप्रियता राष्ट्रातंककारिणाम् उपशमकारयतीति गुणद्वय मिदानीन्तन समस्या समाधान समन्वितं सम्यक् योजयति। श्रीरामः श्रुतिपालने प्रतिनिधिश्चादर्शरूपः सुतो भ्राता वीरयुवा पतिश्च नृपतिर्मित्रञ्च राष्ट्रप्रियः राष्ट्रातंककरान् विराधसदृशान् हत्वा मृधे राक्षसान् राष्ट्रातंककुशिक्षकम् शमयितुं सेतुं चकारो दधौ। भगवती सीता चात्र विश्वकल्याणैक विग्रह राष्ट्रदेवता इति निरूपिता काव्यप्रणेत्रा। तस्याः रावणवधानन्तरं वनवासः श्रीरामसम्मत्या स्वयं स्वीकृतः कश्चन अभिनवः प्रकल्पः। सीता रामं लोककल्याणाय प्रेरयति। इदमेव वैशिष्ट्यं वर्तते अस्य महाकाव्यस्य। राष्ट्राध्यक्षपदे भवानधिपिता लोकस्य भूत्वा कथं पत्नी सन्तत मोहितेन भवता राष्ट्रं समारास्यते सीते मातृगडस्तव स्थितिमिमां द्रष्टुं न शक्यो ध्रुवं स्वामिन् लोकहिताय कूटरचने नूनं समर्थो भवान्। मन्ये सीता स्वयं प्रेरयति भगवन्तं श्रीरामम्। इदं विलक्षणम् उदाहरणं वर्तते भारतीय संस्कृतौ। मानवीय मूल्यानाम् उदारस्थितिः रामकथायाः उच्चतम स्तरे प्रतिष्ठापिते सति सम्भवति। रामचरितस्य अनुकरणेन सनातन संस्कृति संवर्धनं सम्भवति। कुसंस्कृति दुष्प्रभावात् रक्षणं भवितुं शक्नोति। अद्य उदात्त मानवीय मूल्यानां जागरणस्य आवश्यकता वर्तते। रामचरितं सर्वतोभावेन लोकमङ्गलानुप्राणितं वर्तते। लोकनायकस्य कृते अपेक्षिताः सर्वे गुणाः रामस्य व्यक्तित्वे सन्निहिताः वर्तन्ते। गुणशीलता, शक्तिसम्पन्नता, धैर्यं, सर्वलोकप्रियता। मन्ये वक्तुं शक्यते रामस्य चरितम् आचार विचार संस्कारानुप्राणितम्। अद्य न केवलं भारतदेशे अपि तु निखिले विश्वे सांस्कृतिक प्रदूषणस्य विकटा समस्या दरीदृश्यते। रामस्य चरितं समाधानाय प्रेरणास्पदम्। विश्वः आतंकवाद विभीषिका त्रस्तः वर्तते। रामस्य चरितम् आतंकवाद निवारणस्य समाधानरूपम्। राष्ट्रनायकानां कृते प्रेरणापुरुषः श्रीरामः। मन्ये भारतीय संस्कृतेः सञ्चेतनापुरुषः